ಸ್ನೇಹಿತರೆ ಭಾವರಾಮಾಯಣ ಪುಸ್ತಕ ಲೋಕಾರ್ಪಣೆಯ ಶುಭ ಸಂದರ್ಭದಲ್ಲಿ ಬೆಂಗಳೂರಿನ ಪಿ ಎಸ್ ಕಾಲೇಜಿನ ಆವಾರದಲ್ಲಿ ರಾಮಚಂದ್ರಾಪುರ ಮಠದ ಶ್ರೀ ರಾಘವೇಶ್ವರ ಭಾರತೀ ಸ್ವಾಮಿಗಳವರು ಹಾಗೂ ಮಂತ್ರಾಲಯ ಶ್ರೀಗಳವರ ಮತ್ತು ನೂರಕ್ಕೂ ಹೆಚ್ಚು ಗಣ್ಯರ ಆಗಮನಕ್ಕಾಗಿ ಶ್ರೀಮಠದ ಮಾತೆಯರೆಲ್ಲ ಸೇರಿ ಹೂವಿನ ರಂಗೋಲಿಯನ್ನು ಯಾವ ರೀತಿಯಾಗಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಹಾಕುತ್ತಿದ್ದಾರೆ ಯಾವ ರೀತಿಯಾಗಿ ಮೂಡಿ ಬಂದಿದೆ ಅನ್ನೋದನ್ನು ನೋಡೋಣ ಬನ್ನಿ ङ्गम् हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा वदने मुरारेः प्रेम पाप्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे दिशतु सागरसम्भवाय आमीरिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् के करस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनाया बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कैटभारेः धाराधरे स्फुरति यातडिदङ्गनेव मातुः समस्त जगताम् महनीय मूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तम् पदम् प्रथमतः खलु यत् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिह मन्थरमीक्षणार्थं मन्दालसञ्चमकरालय कन्यकायाः विश्वामरेन्द्रपद विभ्रमदानदक्षम् आनन्दहेतुरधिकम् मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दी सहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या लभन्ते दृष्टिः प्रकृष्ट कमलोदर दीप्तिरिष्टाम् पुष्टिम् कृषिष्ट मम पुष्करविष्टरायाः दद्या दयानुपवनो अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममपनीयचिराय दूरम् नारायणप्रणयिने नयनाम्बुवाह गीर्देवतेति गरुड्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै प्रत्यै नमोऽस्तु रमणीयगुणार्णमायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धो नमोस्तु नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापराय नमोस्तु शार्णायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभाय नमोस्तु, दामो नमोस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरचितायै नमोऽस्तु नन्दात्मजवल्लभाई सम्पत्कराणि सकलेन्द्रिय साम्राज्यदानविभवानि साम्राज्यदान विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशङ्कलयन्तु मानि यत्कटाक्षसमुपासना स्य सकलात्तसम्पदः सन्तनोऽपि वचनाङ्गमानसै त्वां हृदयेश्वरीं भजे सदसि जनिलये निलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्धस्तिभिः कनककुम्भमुखावसृष्टस्वर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीम शेषलोकाधिनाथगृहिणीमममृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापूरतनङ्गितैरपाङ्गैः अवलोकय माम किञ्चना प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभागिनः भवन्ति ते भुवि बुध भाविताशया भवन्ति ते भुवि बुधभाविताश्रया